हरिः ओं श्रीगुरुभ्यो नमः महापेरियवा शरणं सुन्दरकाण्डं प्रथमः सर्गः समुद्रलङ्घनं वर्सेस् 141 to 150 साह्यं कृतं ते सुमहत् विक्रान्तस्य हनूमतः क्रमतो योजनशतं निर्भयस्य भये सति रामस्यैष हितायैव याति दाशरथेर्हरिः सत्क्रियां कुर्वता तस्य तोषितोऽस्मि दृढं त्वया ततः प्रहर्षमगमत् विपुलं पर्वतोत्तमः देवतानां पतिं दृष्ट्वा परितुष्टं शतक्रतुम् स वै दत्तवरः शैलो बभूवावस्थितस्तदा हनूमांश्च मुहूर्तेन व्यतिचक्रामसागरम् ततो देवाः गन्धर्वाः सिद्धाश्च परमर्षयः अब्रुवन् सूर्यसङ्काशा सुरसां नागमातरम् अयं वातात्मजः श्रीमान् प्लवते सागरोपरि हनूमान् नाम तस्य त्वं मुहूर्तं विघ्नमाचर राक्षसं रूपमास्थाय सुघोरं पर्वतोपमं दंष्ट्राकरालं पिङ्गाक्षं वक्त्रं कृत्वा नभस्समम् बलमिच्छामहे ज्ञातुं भूयश्चास्य पराक्रमम् त्वां विजेष्यत्युपायेन विषादं वागमिष्यति एवमुक्ता तु सा देवी दैवतैरभिसत्कृता समुद्रमध्ये सुरसा बिभ्रती राक्षसं वपुः विकृतं च विरूपं च सर्वस्य च भयावहं प्लवमानं हनूमन्तम् आवृत्येदमुवाचः